बालक अस्ति तस्य नाम एकलव्य अस्ति स धनुर्विद्या पठितुम् इच्छामि। एकदा स द्रोणाचार्य समीपम् आगच्छत आवदत् च गुरुदेव अहम् अपि धनुर्धर भवितुम् इच्छामि, कृपया मां स्वीकरो। आचार्य प्रत्ये वदत् अहं कौरवान् पाण्डवान् च पाठयामि, अहं शिष्यरूपेण कर्तुं न शक्नोमि। परन्तु आचार्य प्रति तस्य श्रद्धा शिथिला अभवत्। स द्रोणाचार्यस्य एकां मूर्तिम् अरचयत्। स प्रातःकालः सायङ्कालपर्यन्तं स धनुर्विद्या अभ्यासं करोति। सैन्ये सैन्ये कुशल धनुर्धर अभवत्। एकदा दक्षिणवने गुरुद्रोण पाण्डवान् कौरवान् च सह आगच्छत्। एकः कुक्कुरः अभषत्। स अर्जुन धनुष्य उत्थापयति। एकलव्य बाणे कुक्कुरस्य मुखम् उपशीवयति। स द्रोणाचार्य एतत् आगच्छत्। स पृच्छति क तव आचार्य? एकलव्य द्रोणाचार्यस्य मूर्तिम् उत्थापयति। एकलव्य आत्मश्रद्धया गुरुश्रद्धया स्वयं श्रद्धया प्रति